ॐ श्रीपरमात्मने नमः अथ प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयोत्सवः मामकाः पाण्डवाश्चैव किमकुर्वतः सञ्जय संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत पश्यैतान् पाण्डुपुत्राणाम् आचार्यमहती च व्यूढान् द्रुपदपुत्रेण

नायका मम सैन्यस्य सज्ञार्थं ताम्रविमीते भव भीष्माश्य कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामविकर्णश्च सौमदत्तिस्तवै साुदा, साुदा, च च बहवः शूराः मदर्थे त्यक्तजीविताः नाना शस्त्र प्रहरना सर्वे युद्ध विशारदा अपर्याप्तं तदस्माकं बलं भीष्मा भिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमा भिरक्षितं अयनेषु च सर्वेषु यथा भागमवस्थिताः

हन्यन्त सशब्दस्तु मुलोभवत् ततः श्वेते हैर्युक्ते महति स्यञ्जन्ये स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खो ददत्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौंड्रंदो महाशंख भीम कर्ण कर्मा वृकोदर राजा कुंती पुत्रो युधिष्ठि नकुल सह देश सुघोष मणिपुष्पक काश्य परमेश्वास शिखंडी चत दृष्टद्युम्नो विराटश्च सत्यकीशाप्ति द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्र सौ सौभद्रस्य महाबाहुः शङ्खान् दुः पृथक् पृथक् सघोषोद्धार्तराष्ट्राणां हृदयानि व्यधारयत नभस्य पृथिवीञ्चैव तुमुलो व्यनुनादयन अथ व्यवस्थिथान् दृष्ट्वा धार्तराष्ट्राङ्कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्यः पाण्डवः ऋषिकेशन् तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनाय रूपयोर मध्ये प्रथम तापयमेचुत या देवता निरीक्षेहं युद्योद्धू कामनवस्तितान कौमर्य सह योद्धव्यम अस्मिन् रणसमुद्दयमे योत्स्यमानान ये ययतेत्र समागतः धर्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः शाञ्च महीक्षिताम् उवाच पार्थ पैश्यन्तान् समवेतान् कुरुनिति तत्र पश्यस्तिस्तान् पार्थः पितृनतः पितामहान् आचार्यान् मातुलान् भ्रान्तन् पुत्रान् पौत्रान् सखिंस्तथा श्वशुरान् शुहृदश्चैव सेनयेरोभयोरपि तान् सम्यक्षन् स कौन्तेयः सर्वान् बन्धूवस्थितान् कृपया प्रयाविष्टः विशदन्निदमप्रवीत अर्जुन उवाच दृष्टवेवं स्वजनं कृष्ण युयोत्सुं समुपस्थितम् सीदंती मम गात्राणी मुखं च परिशुष्यति वे शरीरे मे रोम हर्षस्य जायते गांडीवं संस्रते हस्तां त्वक्चैव परिदयते न च शक्नोम्यवस्थान्तु भ्रमति वच मे मनः निमित्तानि च पश्यामि विपरितानि केशव न च श्रेयोन्नुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्णन् न राज्यं राज्यन् सुखानि च किन्नोन् राज्येन् गोविन्दकी भोगैर्जीवितेन वा एषमर्थे काङ्क्षितन्

ज्ञानागल गन, ज्ञनातोपी मधुसूदन अपि त्रैलोक्य राज्यस्य हेतो किन्नु मही कृते निहत्य धार्तराष्ट्रन्नः का प्रतिसार्चनार्दन पापमेवाशयदस्मान हत्वै तानत ताईनह तस्मन हार वयम हन्तु धर्तराष्ट्र स्वबान्धवान् स्वजनम् हि कथं हत्वा सुखिनम् श्याम माधव यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं मित्रद्रोहो च पातकम् कथं न ज्ञेयस्माभिः पापा दस्मान्निवर्ति तम् कुलक्षयकृतं दोषम् प्रपश्यत् फिरजनार्दनं कुलक्षये प्रणश्यति कुलधर्मासनातना कुलक्षय हा धर्मे नष्टे कुलं कृत्स्नम् अधर्मो भिवपत्यो अधर्मा भिव भिववात कृष्ण। प्रद्युंती कुलश्रियाशु दुष्टाशुवाश्ने जायते वर्ण शकर संको नरकाय कुलघ्ना कुल्स च पतंति पितरोतोदक्रिया दोशैरेतुल्ना वर्ण वर्णसर कारक उद्य जातिधर्मा कुलधर्माशाता उत्सन्नकूलधर्मा मनुष्याण जनादन नरकेयतवास्यनुशुश्रुमा अहो बत महत्प कर्त व्यवस्था वयम यद्राज्य न हन्तु स्वजनमुद्यताः यदि मां प्रतीकारम् अशस्त्रं शस्त्रपानयः धर्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनसङ्खे विश्रुज्य शशरं चापम शोपसौ विघ्नमानसह ओम तस्य इति श्रीमद् भगवत गीतासु उपनिषस्य ब्रह्म विद्याया योगशास्त्रे श्री कृष्ण अर्जुन संवादे अर्जुन विषाद योगो नाम प्रथमो